प्रीतिकामदः वृंदावन विहाराय गोपालं रूपमुद्वहन् मुरलीवादनाधारी राधायै प्रीतिमावहन् अंशांशेभ्य समुन्मील्य पूर्णरूपकलायुतः श्रीकृष्णचन्द्रो भगवान् नन्दगोपवरोद्यतः धरणीरूपिणी माता यशोदानन्ददायिनी द्वाभ्यां प्रयाचितो नाथो देवक्यां वसुदेवतः ब्रह्मणाभ्यर्थितो देवो देवैरपि सुरेश्वरी जातो वन्या मुकुन्दोपे मुरली वेदरेचिका तया सार्धं वचः कृत्वा ततो जातो महीतले संसारसार सर्वस्वं श्यामलं महदुज्ज्वलम् एतज्ज्योतिरहं वेद्यं चिन्तयामि सनातनम् गौरतेजो विनायस्तु श्यामतेजस्समर्चये जपेद्वाध्यायते वापि स भवेत् पातकी शिवे ब्रह्मा सुरापि च वर्णस्ती च पञ्चमः एतैर्दोषैर्विलिप्येत तेजो भेदान् महेश्वरी तस्मात् ज्योतिर्भुद्वेधा राधा माधव रूपकम् तस्मादिदं महादेवी गोपालेनैव भाषितम् दुर्वाससो मुनेर्मोहे कार्तिक्यां रासमण्डले ततः पृष्ठवती राधा सन्देहं भेदमात्मनः निरञ्जनात् समुत्पन्नं मया धीतं जगन्मयी श्रीकृष्णेन ततः प्रोक्तं राधायै नारदाय च ततो नारदतः सर्वं विरला वैष्णवास्तथा कलौ जानन्ति देवेशि गोपनीयं प्रयत्नतः शठाय कृपणायाथ दाम्भिकाय सुरेश्वरी ब्रह्महत्याम् अवाप्नोति तस्मात् यत्नेन गोपयेत् अथ करन्यासः अस्य श्री गोपाल सहस्रनाम स्तोत्र मंत्रस्य श्री नारद ऋषिः अनुष्टुप् छन्दः श्री गोपालो देवता कामो बीजं माया शक्तिः चंद्रः कीलकम् श्री कृष्ण चंद्र भक्ति रूप फल प्राप्तये श्री गोपाल सहस्रनाम जपे विनियोगः अथवा ॐ ऐं क्लीं बीजं श्रीं ह्रीं शक्तिः श्री वृंदावन निवासः कीलकम् श्री
राधा प्रियं परं ब्रह्म इति मन्त्रः श्रीराधाप्रियं परं ब्रह्म धर्म आदि चतुर्विध पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः धर्मादिसिद्धये जपे विनियोगः ॐ क्लां अंगुष्ठाभ्यां नमः ॐ क्लां अंगुष्ठाभ्यां नमः ॐ क्लीं तर्जनीभ्यां नमः ॐ क्लीं तर्जनीभ्यां नमः ॐ क्लूं मध्यमाभ्यां नमः ॐ क्लीं मध्यमाभ्यां नमः ॐ क्लीं अनामिकाभ्यां नमः ॐ क्लीं अनामिकाभ्यां नमः ॐ क्लूं कनिष्ठिकाभ्यां नमः ॐ क्लीं कनिष्ठिकाभ्यां नमः ॐ क्लः करतलकरपृष्ठाभ्यां नमः कृष्णाभ्यां नमः ॐ क्लां हृदयाय नमः ॐ क्लां हृदयाय नमः ॐ क्लीं शिरसे स्वाहा ॐ क्लीं शिरसे स्वाहा ॐ क्लूं शिखायै वश ॐ क्लीं शिखायै वश ॐ क्लीं कवचाय स्वाहा ॐ क्लीं कवचाय स्वाहा ॐ क्लीं कवचाय हुं ॐ क्लीं कवचाय हुं ॐ क्लूं नेत्रत्रयाय वौष ॐ क्लीं नेत्रत्राय वौष ॐ क्लः अस्त्राय फट् ॐ क्लः अस्त्राय फट् ध्यानम् कस्तूरी तिलकं ललाटपटले कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् वक्षस्थले कौस्तुभम् नासाग्रे वरमौक्तिकं करतले नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणम् वेणुः करे कङ्कणम् सर्वाङ्गे हरिचन्दनं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली कण्ठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणिः गोपालचूडामणिः फुल्लेन्दीवरकान्तिमिन्दुवदनम् फुल्लेन्दीवरकान्तिमिन्दुवदनं बर्हावतं सप्रियम् बर्हावतं सप्रियम् श्रीवत्साङ्कमुदारकौस्तुभधरम् श्रीवत्साङ्कमुदारकौस्तुभधरम् पीताम्बरं सुन्दरम् पीताम्बरं सुन्दरम् गोपीनां नयनोत्पलार्चितम् गोपीनां नयनोत्पलार्चितम् गोपसन्धावृतम् गोपसन्धावृतम् गोविन्दं कलवेणुवादनपरम् गोविन्दं कलवेणुवादनपरम् दिव्याङ्गभूषं भजे दिव्याङ्गभूषं भजे ध्यानम् अथ श्रीगोपाल सहस्रनाम स्तोत्रः प्रारम्भः ॐ क्लीं देवः कामदेवः ॐ क्लीं देवः कामदेवः कामबीजशिरोमणिः कामबीजशिरोमणिः श्रीगोपालो महीपालः श्रीगोपालो महीपालः सर्ववेदाङ्गपारगः सर्ववेदाङ्गपारगः धरणीपालको धन्यः धरणीपालको धन्यः पुण्डरीकः सनातनः पुण्डरीकः सनातनः भूपतिर्भूपतिः शास्ता भूपतिः शास्ता प्रहर्ता विश्वतोमुखः प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता आदिकर्ता महाकर्ता महाकालः प्रतापवान् महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसुः जगद्भर्ता जगद्वसुः मत्स्यो भीमः कुः भर्ता मत्स्यो भीमः कुर्वन्ता हर्ता वाराहमूर्तिमान् हर्ता वाराहमूर्तिमान् नारायणो हृषीकेशो नारायणो ऋषिकेशो गोविन्दो गरुडध्वजः गोविन्दो गरुडध्वजः गोकुलेन्द्रो महाचन्द्रः गोकुलेन्द्रो महाचन्द्रः सर्वरी प्रियकारकः सर्वरी प्रियकारकः कमलामुखलोलाक्षः कमलामुखलोलाक्षः पुण्डरीकशुभावहः पुण्डरीकशुभावहः दुर्वासा कपिलो भौमः दुर्वासा कपिलो भौमः सिन्धु सागर
संगमः सिंधु सागर संगमः गोविन्दो गोपतिर्गोत्रः गोविंदो गोपतिर्गोत्रः कालिन्दी प्रेमपूरकः कालिंदी प्रेम पूरकः गोपस्वामी गोकुलेन्द्रो गोपस्वामी गोकुलेन्द्रो गोवर्धन वरप्रदः गोवर्धन वरप्रदः नन्दादि गोकुलत्राता नन्दादि गोकुलदाता दाता दारिद्र्य भञ्जनः दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वमङ्गलदाता सर्वकामप्रदायकः सर्वकामप्रदायकः आदिकर्ता महीभर्ता आदिकर्ता महीभर्ता सर्वसागर सिन्धुजः सर्वसागर सिन्धुजः गजगामी गजोद्धारी गजगामी गजोद्धारी कामी कामकलानिधिः कामी कामकलानिधिः कलङ्करहितश्चन्द्रो कलङ्करहितचन्द्रो बिम्बास्यो बिम्बसत्तमः बिम्बास्यो बिम्बसत्तमः मालाकारः कृपाकारः मालाकारः कृपाकारः कोकिलास्वरभूषणः कोकिलास्वरभूषणः रामो नीलाम्बरो देवो